नमस्कारः सर्वेभ्यः। अहमस्मि डॉक्टर सौरभ दुबे, श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य साहित्य संस्कृति संकायान्तर्गत साहित्य विभागे सहायकाचार्य रूपेण कार्यरतोऽस्मि। नमस्कार सभी को। मैं डॉक्टर सौरभ दुबे, श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालय नई दिल्ली के साहित्य संस्कृति संकाय के अंतर्गत साहित्य विभाग में सहायकाचार्य पद पर कार्यरत हूँ। इंदिरा गांधी राष्ट्रीय मुक्त विश्वविद्यालय के संस्कृत संकाय अंतर्गत मानविकी विभाग की ओर से संचालित द्वितीय बोध नामक पाठ्यक्रम में आप सभी का स्वागत है। अयि प्रिय छात्राः, अस्मिन् पाठे भवन्तः सर्वे संस्कृत कथानां, संस्कृत गीतानां, हास्यकणिकानां च विषये पठिष्यन्ते। भवन्तः सर्वे अत्र संस्कृत कथानां पठनेन नूतनान् शब्दान् ज्ञास्यन्ते, उत्तमान् विचारान्, समुचिताः प्रेरणाश्च प्राप्स्यन्ते। संस्कृते कथाकथनस्य अभिनवं मार्गम, अभिनवां शैलीं च ज्ञास्यन्ते। प्रिय विद्यार्थियों, आप इस पाठ में संस्कृत कथा तथा संस्कृत गीत और हास्य कणिका के विषय में अध्ययन करेंगे। आप सभी संस्कृत कथा के माध्यम से नए नए शब्दों को, नई शैली को और कथा कथन के नए मार्ग को जानेंगे। कथा शब्दस्य श्रवण मात्रे एव एकस्य विचारस्य, एकस्याश्च प्रेरणायाः निष्कर्षः भवति। कथा नाम जीवनस्य काचित् घटना अथवा काचित् प्रेरणा। मनोभावयुक्तां ऐतिहासिकीं घटनां, वार्तां च कथया पठामः, सा एव कथा रूपेण परिणता भवति। उच्यते अपि सामान्यतः कथ्यते या सा कथा। जो कही जाती है उसे कथा कहते हैं। इस प्रकार से हम संस्कृत में विभिन्न कथा, विविध गीत एवं हास्य कणिकाओं के विषय को विस्तार पूर्वक जानेंगे। संस्कृत कथाः। अत्र वयं संस्कृत कथाः पठिष्यामः। कथा तु वस्तुतः सर्वेभ्यः रुचिकरा भवति। बालः भवतु, ज्येष्ठः भवतु, वृद्धः वा भवतु, प्रायेण सर्वः अपि कथां श्रोतुं यत्नवान् भवति। उक्तमपि कथाप्रियो हि लोकः। अयि भो छात्राः, आयान्तु अत्र वयं संस्कृत कथां पठामः। एका कथा। चतुरः शृगालः। ध्यानेन पठन्तु। एकं वनम् अस्ति, तत्र एकः सिंहः निवसति। सः अतीव क्रूरः। सः प्रतिदिनम् एकं मृगं मारयति, अनन्तरं सानन्दं खादति। एकदा तत्र एकः शृगालः आगच्छति। स च अतीव चतुरः। स सिंहं पश्यति, भीतः भवति। सिंहः शृगालस्य समीपे आगच्छति। तं खादितुं यदा तत्परः भवति तदा शृगालः रोदनं करोति। तदा सः सिंहः शृगालं पृच्छति, भवान् कथं रोदिति? शृगालः वदति, श्रीमन्, वने एकः अन्यः सिंहः आगतवान् अस्ति। सः मम पुत्रान् मारयित्वा खादितवान् अस्ति, अतः रोदनं करोमि। तदा सिंहः पृच्छति, सः अन्यः सिंहः कुत्र वसति? शृगालः वदति, समीपे एकः कूपः, तत्र सः निवासं करोति। सिंहः वदति, अस्तु, अहं तत्र गत्वा इदानीम् एव पश्यामि, तं सिंहं मारयामि। शृगालः वदति, श्रीमन्, आगच्छतु, अहं दर्शयामि। सः शृगालः तं सिंहं कूपस्य समीपे नयति, कूपजलं दर्शयति।
सिंहः तत्र जले स्वप्रतिबिम्बं पश्यति, सः कोपेन गर्जनं करोति, तदा कूपात् प्रतिध्वनिः आयाति, तम् अन्यः सिंहः इति सः चिन्तयति। कुपितः सिंहः अन्यं सिंहं मारयितुं कूपे कूर्दनं करोति, तत्र एव सः मृतः भवति। अतएव शृगालः स्वस्य चातुर्येण आत्मरक्षणं करोति। अनया कथया शिक्षा प्राप्यते बुद्धिर्यस्य बलं तस्य। प्रिय छात्रों, प्रश्न है, सिंहः कीदृशः अस्ति? सिंहः प्रतिदिनं कं मारयति? कः अतीव चतुरः अस्ति? शृगालः सिंहं कस्य समीपे नयति? कः रोदनं करोति? अन्यं सिंहं मारयितुं कूपे कः कूर्दनं करोति? अन्यं सिंहं मारयितुं क्रूरः सिंहः कूर्दनं करोति। एवं प्रश्नाः भवन्ति, तेषां प्रश्नानाम् उत्तराणि भवन्ति। द्वितीया कथा भारतस्य प्रतिष्ठे द्वे। ध्यानपूर्वकं पठन्तु। अस्माकं देशस्य नाम भारतवर्षम् अस्ति। हमारे देश का नाम भारतवर्ष है। एषः एकः बहुभाषाभाषी देशः अस्ति। यह बहुभाषाभाषी देश है। अत्र बहवः प्रदेशाः सन्ति। इस भारतवर्ष में बहुत प्रदेश हैं। एषु प्रदेशेषु बह्व्यः भाषाः व्यवहृताः भवन्ति। इन प्रदेशों में विविध भाषाएं बोली जाती हैं। प्राचीन काले अस्य देशस्य भाषा संस्कृतम् एव आसीत्। संस्कृत भाषा भारतीय भाषाणां जननी अस्ति। अनया भाषया सर्वाः प्रान्तीय भाषाः अनुप्राणिताः प्रभाविताः च सन्ति। संस्कृत भाषा भारतीय भाषाओं की जननी है। इसी संस्कृत भाषा से अन्य भाषाएं अनुप्राणित होती हैं। इयं भाषा अतीव सरला मधुरा च अस्ति। यह भाषा अत्यंत सरल तथा मधुर है। वेदः पुराणम् उपनिषद दर्शनम् अन्यानि च शास्त्राणि संस्कृते एव रचितानि सन्ति। यथा चत्वारः वेदाः ऋक् यजुः साम अथर्ववेदश्च। एवं प्रकारेण बहूनि शास्त्राणि संस्कृतभाषया सन्ति। संस्कृतं पठित्वा जनाः सात्विकाः भवन्ति। अस्याः भाषायाः महत्त्वम् उपयोगितां च दृष्ट्वा अस्माकं पूर्वजैः अस्याः भाषायाः देवभाषा इति अपरं नाम विहितम्। संस्कृतं देवानां मानवानां च वाणी अस्ति। अथ च शब्दराशिः भाषायाः तनुः भवति। संस्कृतभाषायाः शब्दराशिः तस्याः तनुम् अलङ्करोति। प्रीतिः, स्नेहः, आशा, तृष्णा, आसक्तिः इत्येताः संसारे तस्याः रज्जवः सन्ति। संस्कृतभाषानिबद्धस्य दर्शनशास्त्रस्य ज्ञानेन सा रज्जुः शिथिला भवति। भगवद्भक्तिः च अत्र साहाय्यं करोति। संस्कृतवाङ्मये चतुर्दशानां भुवनानाम् उल्लेखः अस्ति। वयं यस्मिन् लोके निवसामः तस्य नाम भूः अस्ति। अस्माकं संस्कृतौ सर्वाः भुवः कुटुम्बरूपाः भवन्ति। वसुधैव कुटुम्बकम् इति अस्माकं संस्कृतेः बीजम् अस्ति। जन्मभूमिः अस्माकं कृते देववत् पूज्या वन्दनीया च भवति। अतएव उक्तं जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। संस्कृतं भारतीय संस्कृतेः पोषकम् अस्ति। संस्कृतं संस्कृतिः च भारतस्य अस्तित्वं ज्ञापयतः। अतएव उच्यते खलु भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। अनया
कथया शिक्षा प्राप्यते। भारतस्य प्राणभूतं वर्तते संस्कृतं संस्कृतिश्च। संस्कृत और संस्कृति भारतवर्ष के प्राण हैं। बोध प्रश्नाः। पठितां कथां ज्ञात्वा प्रश्नानाम् उत्तराणि यच्छन्तु। संस्कृतं भारतीय भाषाणाम् अस्ति। संस्कृतं पठित्वा जनाः भवन्ति सात्विकाः। संस्कृतवाङ्मये उल्लेखः चतुर्दश भुवनानां। भारतीय संस्कृतेः पोषकम् अस्ति संस्कृतं। भारतस्य प्रतिष्ठे द्वे तथा संस्कृतं संस्कृतिस्तथा। इदानीं पंचतंत्रस्य कथामुखम् इति बिन्दुं पठामः। ध्यानपूर्वकं पठन्तु। एकस्मिन् जनपदे महिलारूप्यं नाम एकं नगरम् आसीत्। तत्र अमरशक्तिः नामकः राजा अभवत्। तस्य बहुशक्तिः, उग्रशक्तिः, अनन्तशक्तिः इति त्रयः पुत्राः आसन्। ते परमाः बुद्धिविहीनाः, शास्त्रविमुखाः च आसन्। तान् पुत्रान् शास्त्रविमुखान् अवलोक्य राजा चिन्तितः अभवत्। एकदा सः सचिवान् आहूय उक्तवान्, भवन्तः जानन्ति यत् मम पुत्राः शास्त्रविमुखाः अविवेकिनः च सन्ति। एतान् अवलोक्य मम महद् दुःखं जायते। यथा एतेषां बोधः भवतु तथा कश्चन उपायः करणीयः इति। तत्र एकः मन्त्री अवदत्, एते बालकाः व्याकरणम् अधीत्य अन्यानि शास्त्राणि पठन्तु, ततः परं प्रबुद्धाः भविष्यन्ति। तेषां मन्त्रिणां मध्ये एकः सुमतिः नाम मन्त्री आसीत्। सः उक्तवान् यत् एतेषां प्रबोधनार्थं किमपि संक्षिप्तं शास्त्रम् आवश्यकं। तदर्थं विष्णुशर्मा नाम कश्चन लब्धकीर्तिः समर्थः च ब्राह्मणः अस्ति। तस्मै एतान् समर्पयतु, सः नूनम् एतान् शीघ्रं प्रबुद्धान् करिष्यति। एतद् आकर्ण्य भूपतिः विष्णुशर्माणम् आहूय अकथयत्, भगवन्, मम अनुग्रहार्थं भवान् एतान् मम पुत्रान् कृपया शास्त्रनिपुणान् करोतु। अहं भवतां तोषाय ग्रामशतं दास्यामि। मैं आपको संतुष्ट करने के लिए 100 गांव दूंगा। तत्श्रुत्वा विष्णुशर्मा राजानम् उक्तवान्, देव, अहम् अर्थलिप्सुः नास्मि। मैं अर्थलोभी नहीं हूँ, अतः विद्यायाः विक्रयणं न करोमि। किन्तु भवतः प्रार्थनया षण्मासाभ्यन्तरे भवतः एतान् पुत्रान् अवश्यं नीतिशास्त्रे विचक्षणान् करिष्यामि। राजा तस्य प्रतिज्ञां श्रुत्वा विस्मयचकितः प्रसन्नश्च जातः। तान् कुमारान् तस्मै सादरं समर्प्य सः नृपतिः निर्वृतिं प्राप्तवान्। विष्णुशर्मा महाराजस्य पुत्रान् आदाय ततः प्रस्थितवान्। अपि च मित्रप्राप्ति, मित्रभेद, काकोलूकीय, लब्धप्रणाश, अपरीक्षित कारकाणि इति 5 तंत्राणि रचयित्वा तान् पाठितवान्। ते राजपुत्राः अपि मासषट्केन एव शास्त्र निपुणाः संजाताः। वे राजपुत्र 6 महीनों के अंदर शास्त्र निपुण हो गए। ततः आरभ्य एव एतत् पंचतंत्रम नाम नीतिशास्त्रम सुकुमारमतीनां बालानां कृते भूतले प्रसिद्धम् अभवत्। एतेन कथापाठेन शिक्षा मिलति, ज्ञानम ही परमं श्रेष्ठम। ज्ञान ही सबसे श्रेष्ठ है। बोध प्रश्नाः। कथां पठित्वा प्रश्नानाम् उत्तराणि यच्छन्तु। किं नाम नगरम् आसीत्? महिलारूप्यं नाम। राज्ञः कति पुत्राः आसन्?
पुत्राणां शिक्षार्थं राजा कम् आहूयति। विष्णु शर्मा कति तंत्राणि रचयति। राजपुत्राः कतिषु मासेषु शास्त्रनिपुणाः सञ्जाताः। अन्या कथा। बुद्धिमान् काकः। ध्यानेन शृण्वन्तु प्रियबालाः। एकस्मिन् वने एकः महावृक्षः आसीत्। तत्र कश्चन काकः स्वपत्न्या सह वसति स्म। तत्र वृक्षस्य कोटरे एकः कृष्णसर्पः अपि वसति स्म। यदा प्रातःकाले काकः काकी च आहारार्थं गच्छतः स्म तदा सः कृष्णसर्पः वृक्षम् आरुह्य काकशिशून् खादति स्म। एतेन काकः काकी च महद्दुःखम् अनुभवतः स्म। एकदा काकी काकं प्रति अवदत्, हे प्रिय, सः कृष्णसर्पः अस्माकम् अपत्यानि खादति। भवान् कमपि उपायं चिन्तयतु। तदा काकः विचिन्त्य एकम् उपायं सूचितवान्। तत् उपायं श्रुत्वा काकी सन्तुष्टा अभवत्। तदनन्तरं काकः एकं सरोवरं प्रति गतवान् यत्र नृपस्य पुत्रः स्नानं करोति स्म। तस्य वस्त्राणि आभूषणानि च सरोवरस्य तटे आसन्। योजनानुसारं काकः एकं सुवर्णहारं चञ्चुप्रदेशे धृत्वा वनं प्रति उड्डयनम् अकरोत्। तद्दृष्ट्वा राजसेवकाः काकस्य अनुसरणं कृतवन्तः। काकः वनम् आगत्य आभूषणं महावृक्षस्य कोटरे पातितवान्। एतद्दृष्ट्वा राजसेवकाः तस्मात् कोटरात् तत् आभूषणं स्वीकर्तुं गतवन्तः। तदा तत्र स्थितः कृष्णसर्पः कोपेन ततः बहिः आगतः। तं कृष्णसर्पं दृष्ट्वा राजसेवकाः दण्डप्रहारं कृतवन्तः, येन सः कृष्णसर्पः मृतः। तदनन्तरं राजसेवकाः तं हारं नीतवन्तः। कृष्णसर्पः मृतः इति कारणात् काकः काकी च सुखेन वासं कृतवन्तौ। एतेन कथापाठेन शिक्षा प्राप्यते, उपायेन कार्यसिद्धिः स्यात्। प्रिय विद्यार्थी, इस कथा को पढ़ करके प्रश्नों के उत्तर ढूंढें। काकः कया सह वसते स्म। काकशिशून् कः खादते स्म। कः उपायं सूचितवान्। के काकस्य अनुसरणं कृतवन्तः। दण्डप्रहारेण कः मृतः। धन्यवादः। ध्यानपूर्वकं श्रुतवन्तः इमां कथां भवद्भ्यः सर्वेभ्यः विद्यार्थिभ्यः श्रोतृभ्यः धन्यवादाः।